ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरण सिद्धान्त कौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे अस्माभिः यद्यत् पठितं तदेकवारं स्मरामः। इतः पूर्वम् अस्माकं द्वन्द्वसमासस्य पञ्चमः पाठः प्रवृत्तः। तत्र अस्माभिः वार्तिकं पठितं वर्णानामानुपूर्व्येण, अर्थात ब्राह्मण क्षत्रियादीनां वर्णानां निपात व्यवस्था आनुपूर्व्यानुसारं भवति। यस्य यथा क्रमः वर्तते सः तस्मिन्नेव क्रमे द्वन्द्वसमासे अपि आगत्य तिष्ठति। ततः परम् अस्माभिः वार्तिकं पठितं भ्रातुर्जायसः इति। भ्रातृवाचकानां शब्दानां यदि द्वन्द्वः कर्तव्यः तर्हि तत्र तस्मिन् द्वन्द्वे पूर्वनिपातः ज्येष्ठस्य भ्रातुः भवति। एवं रीत्या तत्रापि एवमेव आनुपूर्व्यम् आश्रियते। ततः कनिष्ठः ततः पश्चात्, ततः कनिष्ठः ततः पश्चात्, ततः कनिष्ठः ततः पश्चात्, एवं रीत्या भ्रातृनामसु शक्यः द्वन्द्वः कथयितुम्। ततः परम् अस्माभिः एकवद्भाव प्रकरणस्य आरम्भः कृतः। द्वन्द्वसमासस्थः एकवद्भावः पठ्यमानः वर्तते। तत्र द्वितीयाध्यायस्य चतुर्थपादस्य प्रथमं सूत्रं तावत् द्विगुरेकवचनम् इति भवति। ततः एकवद्भावव्यवस्था आरभ्यते। तत् सूत्रम् अस्माभिः तत्पुरुषे पठितं, परन्तु इतः परम् इदानीं द्वन्द्वसम्बद्धा एकवद्भावव्यवस्था विशिष्य अस्ति उच्यमाना। अतः तत्र द्वन्द्वश्च प्राणिदूरसेनाङ्गानाम् इति सूत्रं प्रथमतया उक्तम्। तत्सूत्रम् अस्माभिः पठितं। तत्रैव कश्चन सिद्धान्तः अपि दृढतया अस्माभिः ज्ञातः, यश्च सिद्धान्तः उत्तरोत्तरसूत्रेषु सर्वत्र अस्माभिः अस्ति स्मर्तव्यः। कोऽयं सिद्धान्त इति चेत् समाहारस्य एकत्वादेव सिद्धे नियमार्थम् इदं प्रकरणं, तेन प्राण्यङ्गादीनाम् आदिशब्देन तत्र अन्यानि अपि तत्र सूत्राणि अस्माभिः ज्ञातव्यानि। प्राण्यङ्गादीनां समाहारे एव यथा स्यात्, समाहारः एव स्यात्, समाहारः एव यथा स्यात्, इतरेतरयोगद्वन्द्वः यथा न स्यात्, तदर्थं तत्र सः नियमः आविष्क्रियते। भवतु। इतः परम् एकवद्भावस्य अग्रिमं सूत्रम् अस्माभिः पठिष्यते। तत्सूत्रं भवति इत्थम्: अनुवादे चरणानाम् इति। तत्र अनुवादे इति भवति सप्तमी विभक्तेः एकवचनम्। चरणानाम् इति षष्ठी विभक्तेः बहुवचनं भवति। तत्र एतत् सूत्रं प्रति द्वन्द्वश्च प्राणिदूरसेनाङ्गानाम् इति सूत्रात् द्वन्द्वः इत्यनुवर्तते। ततः चरणानाम् इति अनुवर्तते। ततः च एकवचनं, द्विगुरेकवचनम् इत्यतः एकवचनम् इत्यस्य पदस्य अनुवर्तनम् अस्ति। गतसूत्रे द्वन्द्वश्च प्राणिदूरसेनाङ्गानाम् इत्यस्य सूत्रस्य आवृत्तिः तदेव षोडशं सूत्रं यावत् भविष्यति। नाम इतः अग्रे नाम द्वन्द्वश्च प्राणिदूरसेनाङ्गानां ततः आरभ्य आहत्य 15 सूत्राणि एकवद्भावविधायकानि भवन्ति इति तु ह्यः उक्तमेव, परन्तु तत्र द्वन्द्व इत्यस्यापि विषयः विभाषासमीपे इति सूत्रं यावत् गच्छति। विभाषासमीपे इति सूत्रं यावत् द्वन्द्वे एव एकवद्भावव्यवस्था विधायकानि सूत्राणि सन्ति उच्यमानानि। भवतु। अतः उत्तरोत्तरं द्वन्द्वः एकवचनम् इत्यनयोः पदयोः तु सर्वत्र अनुवर्तनम् अस्माभिः ज्ञातव्यमेव। भवतु नाम इदानीं तत्र सूत्रार्थः अवधारणीयः वर्तते।
तदर्थं द्रष्टव्यं मूले सूत्रार्थः कथम् उक्तः। व्याख्याता कथयति चरणानां द्वन्द्वे एकवदिति। सूत्रार्थः मूले अवलोक्यताम्। चरणानां द्वन्द्वे एकवत् स्यात् सिद्धस्योपन्यासे इति। चरणानां चरणाः के तत्तु ज्ञास्यते, परन्तु ये चरणाः वर्तन्ते तेषां यदि द्वन्द्वः कर्तव्यः, चरणवाचकानां शब्दानां यदि द्वन्द्वः कर्तव्यः, तर्हि तस्मिन् द्वन्द्वे तेषाम् एकवद्भावः भवति। समाहारद्वन्द्वे इति तु सर्वत्र अवगन्तव्यम्। यतः सिद्धान्तः अस्माभिः पूर्वं प्रतिपादितः एव अस्ति यत् प्राण्यङ्गादीनां तत्र समाहारद्वन्द्वः एव विवक्षितः, इतरेतरयोगद्वन्द्वः न विवक्षितः। एवं खलु। अतः चरणानां समाहारद्वन्द्वे एकवत् स्यात्, नाम एकवद्भावः भवति सिद्धस्य उपन्यासे। कथयति व्याख्याता कथयति अनुवादः इत्येतद् व्याचष्टे, नाम अनुवादः इत्यस्य अर्थं कथयति। किं कथयति? सिद्धस्य उपन्यासे इति। नाम सिद्धवस्तुनः कथनं सिद्धोपन्यासम् इति भवति, अथवा अनुवादः इति भवति। तत्तद् सिद्धो नाम अनुवादः इत्यस्य अर्थः कः कृतः ग्रन्थकारेण? सिद्धस्य उपन्यासः अनुवादः। तत्र एतस्य एव विषयस्य इतोपि अधिकां स्पष्टतां कुर्वन् कथयति अग्रे। किं कथयति? तत्र व्याख्याता अवगतार्थस्य प्रतिपादनः इत्यर्थः, अथवा प्रतिपादनम् इत्यपि वक्तुं शक्यते। अवगतार्थस्य प्रतिपादनः सः कः अनुवादः भवति इत्यर्थः। नाम यः अर्थः अस्माभिः अवगतः तस्य अर्थस्य कथनं, पुनः कथनं, तस्य उपन्यासः नाम कथनम् अथवा प्रतिपादनम्, अवगतार्थस्य प्रतिपादनम् अनुवादः भवति इति। तद् अस्माकमपि भवति खलु। यथा आचार्यः कथयति, शिष्यः आचार्यस्य कथनम् अवधारयति, अथवा यथा एकं सूत्रम् आचार्येण व्याख्यायते, छात्रेण तद् अवधार्यते, ततः परमाचार्यः वदति, पृच्छति किम् अवगतम्, तर्हि सः यथा यथा आचार्येण उक्तं भवति तद् यथा यथा तेन अवगतं भवति तथा तथा प्रतिपादयति, सः अनुवादः। अतः सिद्धस्य उपन्यासः अनुवादः भवति। यः विषयः सिद्धः वर्तते तस्य उपन्यासः, तस्य कथनम्, अवगतार्थस्य प्रतिपादनम् अत्र अनुवादः भवति इति विषयः अस्माभिः अत्रैव स्पष्टः कर्तव्यः। समीचीनम्। तत्र प्रकृते चरणशब्दः यः वर्तते खलु, तस्यापि अर्थविशेषः वर्तते। तत् प्राक्तनपङ्क्तौ उक्तः, प्राक्तनपङ्क्तिः त्यक्ता अभूत्, तत्रापि पश्यन्तु। शाखाध्येतृविशेषाश्चरणाः, व्याख्यायाः प्राक्तनपङ्क्तिं पश्यन्तु। शाखाध्येतृविशेषाः चरणाः। वेदस्य शाखाः भवन्ति, वयं जानीमः, तेषाम् अध्येतारः भवन्ति इत्यपि वयं जानीमः। तत्तच्छाखायाः तदध्येतारः भवन्ति। माध्यन्दिनशाखायाः अध्येतारः केचन भवन्ति, वाजसनेयशाखायाः अध्येतारः केचन भवन्ति। एवं भिन्नभिन्नशाखानाम् अध्येतारः तत्तत् देशे विद्यमानाः जनाः भवन्ति।
अतः चरणशब्देन अत्र शाखाध्येतारः उच्यन्ते, शाखायाः अध्येतारः चरणाः कथ्यन्ते। गोत्रञ्च चरणैः सह इत्यत्रापि अस्माभिः चरणशब्दस्य अर्थकथनसमये तत्र जातेः लक्षणविवरणवेलायां पठितमासीत् क्व स्त्रीप्रत्ययप्रकरणे। सकृदाख्यातनिरग्राह्य लिङ्गानाञ्चन सर्वभाक् गोत्रञ्च चरणैः सह, सकृदाख्यातनिरग्राह्य लिङ्गानाञ्चन सर्वभाक् तृतीयं पादं विस्मरन्नस्मि। गोत्रञ्च चरणैः सह इति तत्र चरणशब्दस्य अस्माभिः मूले एव तत्र व्याख्यानं कृतमासीत्। समीचीनम्। अतः शाखायाः अध्येतारः ये सन्ति ते अत्र चरणशब्देन अवगन्तव्याः। चरणः पादस्यापि एकः अर्थः भवति। सः पादः प्राण्यङ्गवाचकः पादः चरणः सः तु अत्र न गृह्यते, अत्र शाखायाः अध्येता एव गृह्यते। व्याख्यानात् लक्ष्यानुसारं च भाष्यादीनां ग्रन्थप्रामाण्यात् च कथयति तद्वाचिनां परस्परद्वन्द्वे एकवत् स्यात्। चरणवाचकाः ये सन्ति शब्दाः तेषां समाहारद्वन्द्वे इत्यपि न विस्मर्तव्यम्। इतः परमग्रे द्वन्द्वे इत्येव वक्ष्यते, परन्तु सर्वत्र एषु एकवद्भाव विधायकेषु सूत्रेषु समाहारद्वन्द्वः एव अस्माभिः बुद्धौ स्थापनीयः। कुतः? तथा सिद्धान्तः आविष्कृत इति कृत्वा। समीचीनम्। अग्रे कथयति अनुवाद इत्येतद् व्याचष्टे तदस्माभिः पठितमेव सिद्धोपन्यासः नाम अवगतार्थस्य प्रतिपादनः इत्यर्थः। अस्तु। अतः आहत्य एवं सूत्रार्थः लभ्यते चरणानां द्वन्द्वे एकवत् स्यात् सिद्धस्य उपन्यासे इति। समीचीनम्। तत्र वार्तिकेन कश्चन इतोपि नियमः उच्यते। कः नियमः? तद्वार्तिकं पठित्वा ज्ञास्यते। वार्तिकं किमस्ति? स्थेणोर्लुङीति वक्तव्यम् इति। स्था च इण् च स्थेणौ तयोः स्थेणोः इति। तत्र षष्ठी विभक्तेः द्विवचनं भवति स्थेणोः इति। लुङि लुङि इति लुङ् इति शब्दस्य सप्तमी विभक्तेः एकवचनं भवति। इति इति अव्ययं वर्तते, वक्तव्यम् इति प्रथमान्तं वर्तते। समीचीनं भवतु। वार्तिकस्य कः अर्थः? वार्तिकेन एतेन किमस्ति उच्यमानम्? तदर्थमस्माभिः वार्तिकस्य अर्थः पठनीयः। किं कथयति? लुङि इति प्रत्येकम् अन्वयाभिप्रायम् एकवचनम्। नाम लुङि इत्यत्र एकवचनं प्रयुक्तं, तस्य प्रत्येकम् अन्वयः वर्तते। नाम स्था इत्यनेन अपि अन्वयः वर्तते। कस्य? लुङि इत्यस्य वार्तिके विद्यमानेन स्था इति इत्यनेन धातुना अपि इत्यत्र धातावपि अन्वयः वर्तते वार्तिके विद्यमानस्य लुङि इति शब्दस्य अथवा लुङि इति पदस्य। एवमेव इण इति धातौ अपि लुङि इति पदस्य अन्वयः वर्तते। अतः प्रत्येकम् अन्वयाभिप्रायपरकम् अत्र एकवचनं प्रयुक्तं वर्तते। स्था अपि च इण् अनयोः उभयोः मिलितयोः धात्वोः किञ्चन एकम् एव लुङ्लकारस्य क्रियापदं तु न सम्भवति। स्था इत्यस्य पृथक् लुङ्लकारः भवति, पृथक्तया लुङ्लकारस्य क्रियापदं भवति। इण् इति इणगतौ इति धातोः पृथक्तया लुङ्लकारस्य क्रियापदं भवति। एवं खलु? अतः लुङि इति प्रत्येकम् अभिसम्बध्यते, प्रत्येकं तस्य अन्वयः भवति। अतः
प्रत्येकम् अन्वयाभिप्रायम् अत्र एकवचनं वार्तिके लुङि इत्यत्र अवगन्तव्यम्। व्याख्यानात् अस्तु, यतः व्याख्यानं किं, यतः लुङ् स्थाधातोः अपि लुङ् अपेक्षितः, इण् धातोः अपि लुङ् अपेक्षितः इति कथयति। वार्तिकार्थम् अधुना पश्यन्तु। लुङन्ते स्थाधातौ लुङन्ते इण् धातौ च प्रयुज्यमाने एव अनुवादे चरणानां द्वन्द्वः एकवद् भवति इति वक्तव्यम् इत्यर्थः। पुनः आलोचयिष्यामः, पुनः विचारयिष्यामः वार्तिकार्थं। ततः पूर्वं विषयमेकं स्मारयितुम् इच्छामि। स्था इति धातुः कस्मिन् अर्थे इति चेत् गतिनिवृत्त्यर्थे, ष्ठा गतिनिवृत्तौ इति। इण इति धातुः कस्मिन् अर्थे इति चेत् गतौ, गत्यर्थः एव सः अपि। आम्, उपसर्गयोजनेन कदाचित् अर्थान्तरं लभ्यते, तत्तु वयं जानीमः एव। उपसर्गेण धात्वर्थः बलादन्यत्र नीयते, प्रहाराहार विहार संहारादिवत् इति अस्ति प्रसिद्धिः भवतु नाम। तदपि पठिष्यामः वयं तिङन्तेषु भवतु नाम। किं कथयति, लुङन्ते स्था धातौ लुङन्ते इण धातौ च प्रयुज्यमाने एव अनुवादे चरणानां द्वन्द्वे एकवद् इति वक्तव्यम् इत्यर्थः। नाम सूत्रेण यद्यद् उच्यमानं वर्तते तद् तदा एव भवति। अनुवादे चरणानाम् इति या व्यवस्था उच्यमाना वर्तते तदा एव भवति यदा तद्योगे तत्र स्था धातोः लुङन्तं क्रियापदम् अपि किमपि वाक्ये पठितं भवति, अथवा इणगतौ इति धातोः लुङन्तं क्रियापदमपि वाक्ये यदा भवति तद्योगे एव, तस्य प्रयोगे सत्येव, तत्प्रयुज्यमाने एव अनुवादे चरणानाम् इत्यनेन एकवद्भावः भवति, अन्यथा न भवति। यदि अन्यस्य लकारस्य यत्किमपि क्रियापदं तत्र वर्तते तदा तु एषा व्यवस्था न भवति। समीचीनम्। अतः तत्र उच्यते उदाहरणे प्रविशामः। कठकलापमिति कथम् उदाहरणं मूलं पश्यन्तु। उदगात् कठकलापमिति। उदगात् आदौ इत्यस्य अर्थं कुर्वन् अस्ति व्याख्याता। उदगात् अर्थात् प्रादुरभूत् इत्यर्थः। खलु तत्र इण धातोः लुङि इदं क्रियापदं भवति। किं? प्रादुरभूत् इति। तत्र प्रादुर् इत्यस्य क्रियातः पूर्वप्रयोगः भवति तस्य गतित्वात्। गतित्वं कथमिति तु तत्र साक्षात् प्रभृतीनि च अथवा गतिप्रकरणे द्रष्टव्यम्। प्रादुर् इत्यस्य गतित्वं कथं भवति। यथा आविष्करोति तत्र आविस् इत्यादीनां गतित्वात् पूर्वप्रयोगः भवति उपसर्गादिवत्, तद्वद् एतेषाम् ते प्राग्धातोः इत्यनेन ते के ते गत्युपसर्गसंज्ञाः इति। अतः एव प्रादुर्भवति, प्रादुरभूत् इत्यादयः प्रयोगाः अपि सिद्ध्यन्ति। एवं खलु। अतः प्रादुरभूत् तत्र पश्यन्तु, प्रादुर् इति उपपदे सति अभूत् इति यद् क्रियापदं वर्तते तत् क्रियापदं लुङ् लकारे भवति इति वयं जानीमः। अयम् अर्थः कस्य कृतः अस्माभिः प्रादुरभूत् इति चेत् उदगात् इत्यस्य कृतः। उदगात् इति मूले यद् उक्तं क्रियापदं तत्र लुङ् लकारः वर्तते। अतः तस्य लुङन्तस्य क्रियापदस्य लुङन्तत्वेनैव अर्थकथनं कृतं व्याख्यात्रा। किं? प्रादुरभूत् इति।
वस्तुतः उदगात् तत्र उद् इति उपसर्गपूर्वकात् इणगतौ इति धातोः सः तत् क्रियापदं वर्तते। यतः इणगतौ इति धातोः लुङ्लकारे प्रथमपुरुषे एकवचने अगात् इति प्रयोगः भवति, अतः उद् अगात् उदगात् इति भवति। समीचीनम्। उदाहरणमस्ति उदगात् काठकलापम्। अस्य अर्थः कः इति चेत् तत्र कठशाखाः याः वर्तन्ते अथवा कालापशाखाः याः वर्तन्ते तासां शाखानां पुनरुदयः सञ्जातः। कठशाखायाः अपि च कालापशाखायाः पुनः उदयः संजातः। अतः अत्र वस्तुतः तत्र कठाश्च कालापाश्च एवं रीत्या विग्रहः भवति, एवं खलु। समासः कठसु अलौकिक विग्रह कठजस् कालापजस्। समासः प्रातिपदिकसंज्ञा सुबलुक कठकालाप। ततः प्रकृते अनुवादे चरणानाम् इत्यनेन अनुवादार्थे गम्यमाने चरणवाचिनम् उभौ अपि शब्दौ स्तः इति कृत्वा एकवद्भावः भवति। काठकालापसु तस्य स्थाने अम् पूर्वरूपं नपुंसकत्वं तु भवत्येव, अतः एव अम् इति जातः। अतः काठकालापम् इति प्रयोगः भवति इति। एवमेव अग्रे प्रत्यष्ठात् कौथुमम् इत्यपि अस्माभिः साधयिष्यते। भवतु तर्हि तत्र इति तु सामान्यः अर्थः अस्माभिः दृष्टः। इदानीं विशेषस्य अर्थस्य परिज्ञानाय अत्र विद्यमानः कश्चन प्रक्रियाक्रमः अस्माभिः द्रष्टव्यः वर्तते। समीचीनम्। सः क्रमः व्याख्यात्रा उच्यमानः वर्तते, ध्यानेन अवधारणीयः। उदगात् काठकलापम् इति काठकलापम् इत्यस्य प्रक्रियाक्रमः उच्यमानः वर्तते। कथयति कठेन प्रोक्तम् अधीयते इति कठाः। एवं खलु। चरणशब्देन शाखाध्येतृत्वम् इति अस्माभिः ज्ञातं वर्तते। नाम शाखायाः अध्येता यः अत्र भवति सः कठशब्देन व्यवह्रियते, तत्र चरणशब्देन व्यवह्रियते। अतः किं कथयति कठेन प्रोक्तम् अधीयते इति कठाः। नाम कठेन यत् प्रोक्तं वर्तते तस्य अध्ययनं ये कुर्वन्ति ते के भवन्ति, ते कठाः भवन्ति। तर्हि तत्र आदौ कठेन प्रोक्तम् इत्यस्मिन् अर्थे कठम् इति प्रयोगः साधनीयः। कठेन प्रोक्तं कठम्, तत्कठं ये अधीयते, नाम तत्कठं ये पठन्ति ते कठाः भवन्ति। अर्थद्वयस्य युगपदेव कथनं कृतवान् कः व्याख्याता। तत्र आदौ एकम् अर्थं गृह्णन्तु। किं कठेन प्रोक्तम् अधीयते। ततः पूर्वं प्रथमः अर्थः कः अस्ति, कठेन प्रोक्तं किं भवति, कठं भवति। तत्र कथयति अग्रे वैशम्पायनान्ते वासित्वाण्णिनिः। वैशम्पायनान्ते वासिभ्यश्च इति तद्धितेषु किञ्चन सूत्रम् अस्माभिः पठ्यते खलु। अस्तु, तद् अग्रे आगमिष्यति। अतः वैशम्पायनान्ते वासित्वात् णिनि प्रत्ययः भवति। कस्मात्, कठ इति शब्दात्। आम्, सूत्रम् एवं भवति तद् कलापि वैशम्पायनान्ते वासिभ्यश्च, चतुर्थाध्यायस्य तृतीयपादे भवति तत् सूत्रम्। अग्रे पठिष्यते अस्माभिः, तद्धितेषु पठिष्यते। अतः तेन सूत्रेण कलापि वैशम्पायनान्ते वासिभ्यश्च इत्यनेन सूत्रेण कठशब्दात् णिनि प्रत्ययः भवति। कस्मिन् अर्थे, तेन प्रोक्तम् इत्यस्मिन् अर्थे। का स्थितिः जायते, कठणिनिः। कथयति अग्रे
तस्य कठचरका लुक् इत्यनेन सूत्रेण लुक् भवति। समीचीनम्। कठेन प्रोक्तम् इत्यस्मिन् अर्थे यः णिनि प्रत्ययः क्रियते तस्य णिनि प्रत्ययस्य कठचरका लुक् इत्यनेन लुक् भवति। किम् अवशिष्यते? कठ इत्येव अवशिष्यते। तर्हि सु अम् कठम् इति प्रयोगः भवति। तर्हि कठम् इत्यस्य को अर्थः? कठेन प्रोक्तम् कठम्। ततः अपरः अर्थः प्राक्तनपङ्क्तौ कः उक्तः? पश्यन्तु। अधीयते नाम कठेन यत् प्रोक्तं तद् अधीयते ये ते कठाः भवन्ति। तर्हि आदौ कठेन प्रोक्तम् इत्यस्मिन् अर्थे अस्माभिः रूपं साधनीयं। किं? कठम्। तत् कठं ये अधीयते ते कठाः भवन्ति। तर्हि तत् कठं ये अधीयते तत् कठम् अधीयते इत्यस्मिन् अर्थे यः प्रत्ययः भवति सः प्रत्ययः अत्र कर्तव्यः इति चेत् कठम् अधीयते इत्यस्मिन् अर्थे तदधीते तद्वेद इत्यनेन सूत्रेण अण इति प्रत्ययः भवति। अतः का स्थितिः भवति? कठ अण। तस्यां स्थितौ कथयति अग्रे व्याख्याता। किं कथयति पश्यन्तु। ततः अध्येतृप्रत्ययस्य प्रोक्ताल्लुक् इति लुक्। नाम कठ अण इत्यत्र कठशब्दात् तदधीते तद्वेद इत्यनेन यः अण प्रत्ययः कृतः तस्यापि लुक् भवति। केन? प्रोक्ताल्लुक्। प्रोक्तात् तद् प्रोक्तात् नाम प्रोक्तवाचकात् तद् प्रोक्तं किं वर्तते? कठ इति वर्तते। यतः तत्र प्रोक्तार्थे णिनि कृतः आसीत् तस्य लुक् कृतः वर्तते। लुक् कृतश्चेदपि प्रत्ययलक्षणत्वेन तस्य तत्र स्थितिः तु वर्तते एव। अतः प्रोक्तात् तत्र लुक् भवति। अतः तत्र अध्येतृवाचकस्यापि अत्र लुक् भवति। किम् अवशिष्यते इति चेत् तत्र कठ इत्येव अवशिष्यते। अतः बहुवचने जसि सति कठाः इति प्रयोगः लभ्यते। तर्हि आहत्य कठाः इत्यस्य कः अर्थः? नाम कठेन यत् प्रोक्तं तस्य अध्येतारः तद् कठेन प्रोक्तं कठं ये अधीयते ते भवन्ति कठाः इति। समीचीनम्। कठ इति काचित् शाखा वर्तते। कठेन यद् उक्तं नाम कठ ऋषिणा यद् उक्तं तद् कठं तत् शाखा विशेषः तस्य अध्ययनं ये कुर्वन्ति ते भवन्ति कठाः। समीचीनम्। अतः चरणशब्दस्य कथं सम्बन्धः अस्ति इति भवन्तः इदानीं व्युत्पत्त्या ज्ञातवन्तः स्युः इति अहं भावयामि। चरणं नाम शाखायाः अध्येता इति अस्माभिः पूर्वं स्पष्टीकृतमेव। कठकालापम् इति निर्मातव्यं खलु। अतः कालाप इति शब्दः कथं सिद्ध्यति तदग्रे कथयति। अधुना कालापविषये कथयति। किम्? कलापिना प्रोक्तम् अधीयते इति कालापाः। समीचीनम्। तत्र कलापिना प्रोक्तम् इत्यस्मिन् अर्थे कथयति अग्रे प्रोक्तार्थे कलापिनः अण। प्रोक्तार्थे कलापिनः अण प्रत्ययः कलापिनोण इत्यनेन अण प्रत्ययः भवति। का स्थितिः जायते? कलापिन् अण प्रोक्तार्थे अस्ति अयम् अण। समीचीनम्। ततः एकं तत्र दीर्घं वार्तिकम् अस्माभिः अग्रे तद्धितेषु एव पठिष्यते। तद्दीर्घं वार्तिकम् एवं भवति। नान्तस्य टिलोपे सब्रह्मचारी पीठ सर्पि कलापि कौथुमि तैतिलि जाज्जलि लांगलि शिलालि शिखण्डि सूकर सद्म सुपर्वणामुपसंख्यानम्। तदा वार्तिकमत्र लाघवेन उक्तवान् एषः व्याख्याता। तत् कथयति सब्रह्मचारी पीठ सर्पि इत्यादिना टिलोपः अनेन सूत्रेण अनेन वार्तिकेन टिलोपः भवति। कस्य? कलापिन् इत्यत्र नकारान्तं पदं भवति। कलापम् अस्य अस्ति इति कलापिन्। अतः कलापिन् अण इत्यस्मिन् प्रोक्तार्थे अण यः कृतः आसीत् कलापिन् अण इत्यस्मिन् अर्थे टिलोपः भवति। किम् अवशिष्यते? कलाप् टीकाः तत्र इन् इति तस्य लोपः भवति। कलाप् अण इति अवशिष्यते। कथयति कलाप अण इत्यवस्थायां आदिवृद्धिः अपि भविष्यति। यतः अण अस्ति णित् अतः कालाप अ इति अस्ति अस्माकं सविधे सद्यः स्थितिः।
कालाप इत्यवस्थायां कथयति अग्रे। ततः अध्येत्रणः नाम तदधीते तद्वेद इत्यस्मिन् अर्थे यः विहितः अण् स च कस्मात् भविष्यति कालाप इत्यस्मात् भविष्यति। कालाप अण् तस्य लुक् केन प्रोक्ता लुक् यथा गत उदाहरणे तद्वत् अत्रापि प्रोक्ता लुक् इत्यनेन लुक् क्रियते। किम् अवशिष्यते? कालाप इत्येव अवशिष्यते। तर्हि कलापिना प्रोक्तं ये अधीयते ते भवन्ति कालापाः। कठेन प्रोक्तम् अधीयते ये ते भवन्ति कठाः। नाम कठशाखायाः अध्येतारः कठाः। कलाप तत्र कालापशाखायाः अध्येतारः भवन्ति कालापाः इति। समीचीनम्। अतः तत्र कथयति अग्रे कठानां कालापानां च समाहारः इति विग्रहः। समीचीनम्। ततः अग्रे प्रक्रिया अस्माभिः उक्ता एव पूर्वमपि। अलौकिक विग्रहः, समासः, प्रातिपदिक संज्ञा, सुबुलुक्। किम् अवशिष्यते इति चेत् कठकालाप इति अवशिष्यते। तत्र अनुवादे चरणानाम् इत्यनेन सूत्रेण एकवद्भावः भवति। समाहारद्वन्द्वः अयम् इति कृत्वा सनपुंसकमित्यनेन नपुंसकत्वं भवति। ततः एकवद्भावस्तु कृत एव इति कृत्वा सु प्रत्ययः तस्य स्थाने अम् ततः पूर्वरूपम् अतः कठकालापम् इति सिद्ध्यति। उदगात् कठकालापम् तत्र इण धातोः क्रियापदस्य लुङः क्रियापदस्य तत्र अनुप्रयोगः अपि वर्तते एव। अतः एकवद्भावः भवति। तस्य लुङः इण धातोः क्रियापदस्य अनुप्रयोगो यदि न भवति तर्हि तु अयम् एकवद्भावः न भवति इत्यपि स्मर्तव्यम्। समीचीनम्। अग्रिमं क्रियापदं पश्यामः। अग्रिमम् उदाहरणं पश्यामः। इदानीं ष्ठागतिनिवृत्तौ इति धातोः योगे सति उदाहरणं कथयति। किम्? प्रत्यष्ठादिति उदाहरणमस्ति मूले। प्रत्यष्ठात् कठकौथुमम् इति। तत्र आदौ प्रत्यष्ठात् इति विषये कथयति। इति क्रियापदविषये कथयति प्रतिपूर्वात् स्थाधातोः लुङिरूपम्। तत्र स्थाधातोः लुङि किं भवति? किं क्रियापदं भवति? अस्थात् इति। प्रति उपसर्गः यदा योज्यते तदा तत्र उपसर्गात् सुनोति सुवति इत्यादिना सूत्रेण स इत्यस्य स्थाधातौ विद्यमानस्य सकारस्य षत्वं भवति। अतः प्रत्यष्ठात् वस्तुतः उपसर्गरहितं क्रियापदं किम्? अस्थात् इति। परन्तु प्रति इति उपसर्गस्य योजनेन षत्वं भवति। प्रत्यष्ठात् इति लुङि प्रयोगः श्रूयते। समीचीनम्। तत्र उदाहरणम् अग्रे यद् उक्तम् वस्तुतः इदं समग्रमेव उदाहरणमस्ति। प्रत्यष्ठात् कठकौथुमम्। परन्तु तत्र कठकौथुमम् इति विषये अधुना अग्रे कथयति। किम्? कठकौथुमम् इति कथयति कठेन प्रोक्तम् अधीयते इति कठाः। तत्पूर्वम् अस्माभिः साधितमेव। तद्वद् अत्रापि कठाः साधनीयाः। कठाः इति पदं साधनीयम्। कौथुमम् इति विषये कथयति। कौथुमिना प्रोक्तम् अधीयते इति कौथुमाः। नाम कौथुमिना यत् प्रोक्तम् तेन तस्य अध्ययनं ये कुर्वन्ति ते भवन्ति कौथुमाः। कथयति प्रोक्ते अर्थे तेन प्रोक्तम् इत्यनेन अण्। कस्मात् शब्दात्? कौथुमिन् इति शब्दात्। तदेव दीर्घं वार्तिकं सब्रह्मचारी पीठसर्प इत्यादिना इति वार्तिकेन टिलोपः। कौथुमिन् इति शब्दे यः इन् अस्ति तस्य लोपः।
कौथुम अणहणीति सति आदिवृद्धौ सति औकारः एव लभ्यते, विशिष्य तत्र परिवर्तनं न भवति इति। तर्हि कौथुमिन् कौथुम इति खलु स्थितिः लब्धा, कौथुम इति लभ्यते। कौथुम इति शब्दात् तदधीते तद्वेद इत्यनेन सूत्रेण तद् अधीते इत्यस्मिन् अर्थे अणप्रत्ययः क्रियते। का स्थितिः जायते? कौथुम तत्स्यां स्थितौ कथयति व्याख्याता अग्रे। किं ततः अध्येत्रणो लुक् नाम अध्ययन अर्थे अथवा अध्येतुः अर्थे यः अण विधीयते, केन? तदधीते तद्वेद, तस्य अणः लुक्। एवं खलु, केन? प्रोक्ता लुक्, यथा पूर्वं पठितं तद्वद् अत्रापि किम् अवशिष्यते? कौथुम इत्येव अवशिष्यते। अतः कौथुमिना यत् प्रोक्तं कौथुमं, तत् कौथुमं ये पठन्ति, ते ये अधीयते, ते भवन्ति कौथुमाः। अतः अत्र विग्रहः क्रियते। किं वदति अग्रे? किं कठानां कौथुमानां च समाहारः इति विग्रहः क्रियते। अथवा कठाश्च कौथुमाश्च तेषां समाहारः इति वा विग्रहः, वस्तुतः तथैव विग्रहः कर्तव्यः। अत्र तु अर्थगतः विग्रहः उच्यते। ततः परम् अलौकिक विग्रहः कथं? कठ जस्, कौथुम जस्, चार्थे द्वन्द्वः समासः प्रातिपदिकसंज्ञा सुबुलुक्, कठ कौथुम इति अवशिष्यते। तर्हि तत्र अनुवादे चरणानाम् इत्यनेन सूत्रेण समाहारनपुंसकस्य अस्य एकवद्भावः क्रियते। एकवद्भावे सति एकवचनस्य प्रत्ययः तत्र उत्पद्यते सु, तस्य स्थाने अमादेशः। तस्य अमादेशे सति पूर्वरूपादिकं कृत्वा कठकौथुमम् इति प्रयोगः सिद्ध्यति। समीचीनम्। अर्थं कथयति। यदा कठाः कलापाश्च उदिताः, नाम तत्र कठ शाखाध्येतॄणाम् अपि च कालापशाखाध्येतॄणाम् उदयः यदा सञ्जातः, उदिताः, यदा च कठाः कौथुमाः प्रतिष्ठिताः। उदिताः इति अर्थः कुतः लब्धः? तत्र प्रथमे उदाहरणे उदगात् इति क्रियापदात् अयम् अर्थः लभ्यते। अग्रे किमुच्यते? यदा कठाः कौथुमाश्च प्रतिष्ठिताः। प्रतिष्ठिताः इति अर्थः कुतः लब्धः इति चेत् द्वितीये उदाहरणे प्रत्यष्ठात् इति क्रियापदद्वारा लब्धः। प्रति उपसर्गपूर्वकात् तत्र प्रतिष्ठार्थः अवगतः भवति। यतः प्रतिष्ठा इत्यत्रापि प्रति उपसर्गपूर्वकः स्थाधातुरेव वर्तते। पुनः अवधानेन पश्यन्तु, अर्थकथनं क्रियमाणमस्ति अधुना उदाहरणयोः द्वयोः अपि। यदा कठाः कालापाश्च उदिताः, नाम तेषां यदा उदयः सञ्जातः, यदा कठाः कौथुमाश्च प्रतिष्ठिताः, यदा तेषां प्रतिष्ठा जाता, केषां? कठानां कौथुमानां च, तदा किञ्चिद् इदं वक्तव्यम् इति कृतसंकेतयोः जनयोः, द्वयोः जनयोः इति मध्ये अध्याहारं कृत्वा वाक्यमिदम् अवगन्तव्यम्। तदा किञ्चिदिदं वक्तव्यम् इति कृतसंकेतयोः इदं वाक्यद्वयम्। नाम किञ्चिद् इदं वक्तव्यं। किं वक्तव्यम्? उदगात् कठकलापम्, प्रत्यष्ठात् कठकौथुमम्। किञ्चित् इदं वक्तव्यं, नाम किञ्चित् तत्र वचनं वक्तव्यमिति कृतसंकेतयोः, परस्परं कृतसंकेतयोः द्वयोः जनयोः इदं वाक्यं व्यवह्रियते इत्यर्थः। समीचीनम्। तत्र तत्त्वबोधिनीं पश्यन्तु अधिकस्पष्टतायै। उदगादिति कथयति अग्रे। किं कथयति पश्यन्तु। इह यदा कठेषु कालापेषु च प्रतिष्ठितेषु
उदितेषु किम् इह यदा कठेषु कालापेषु च प्रतिष्ठितेषु उदितेषु च आवाभ्यां तत्र गन्तव्यम् इति संकेतयित्वा तत्संकेतं विस्मृत्यासीनं प्रति इदम् उच्यते इति। नाम अभिप्रायं पश्यन्तु। कठेषु कालापेषु च प्रतिष्ठितेषु उदितेषु च, नाम कठानां कालापानाम् अथवा कौथुमानां यदा उदयः वा प्रतिष्ठा वा जाता भवति तदा द्वौ जनौ कौचित् स्तः ताभ्यां भाष्यमाणं वर्तते। तैः उच्यते उदितेषु, नाम तेषु उदितेषु अथवा प्रतिष्ठितेषु, केषु कठेषु कालापेषु अथवा कौथुमेषु वा, तर्हि आवाभ्यां तत्र गन्तव्यम्। नाम यत्र कठानाम् अथवा कालापानाम् उदयः अथवा प्रतिष्ठा जाता वर्तते, तेषाम् उदयः प्रतिष्ठा नाम तेषाम् अध्ययनम् एव, यत्र अध्ययनं जायमानं वर्तते तत्र आवाभ्यां तत्र गन्तव्यम् इति संकेतयित्वा, नाम मिथः संकेतः तत्र कृतः भवति इति संकेतयित्वा तत्संकेतं विस्मृत्यासीनं, नाम तस्य संकेतस्य विस्मृतौ आसीनं, नाम विस्मृतौ यः उपविष्टवान् अस्ति तं विस्मृत्यासीनं प्रति इदं वाक्यम् उच्यते। किं पश्यतु भोः, उदगात् कठकलापं पश्यतु, प्रतिष्ठात् कठकलापं कठकौथुमम् इति। तर्हि द्वाभ्यां चर्च्यमानमासीत् पूर्वम्, आवाभ्यां तत्र गन्तव्यम्, कठेषु आवाभ्यां भाव्यम्, कालापेषु आवाभ्यां भाव्यम् अथवा कौथुमेषु आवाभ्यां भाव्यम्। कुतः भाव्यं? तत्र भिन्नानि प्रयोजनानि भवितुम् अर्हन्ति। तत्र गत्वा तस्याः शाखायाः अध्ययनम् अस्माभिरपि आवाभ्यामपि कर्तव्यम्। गन्तव्यमिति संकेतयित्वा, परस्परं तत्र संकेतः कृतः आसीत् गच्छामः इति, परन्तु संकेते कृते सति तयोः कश्चन एकः विस्मृतवान्। अतः तस्मिन् तं विस्मृत्यासीनं जनं प्रति, यः विस्मृतवान् प्रति, तस्य कृते तं प्रति इदम् उच्यते। पुनः उच्यते किम्? उदगात् कठकलापं प्रत्यष्ठात् कठकौथुमम् इति। अतः तत्सन्दर्भे तत्र सः शब्दः चरणवाचकः अपि भवेत्, अपि च अनुवादशब्दस्य तावता अस्माभिः अर्थः उक्तः अधः, तत्त्वबोधिनीमाश्रित्य बालमनोरमां च आश्रित्य। अतः अनुवादे गम्यमाने स्था धातोः इणगतौ इति धातोः च लुङ्लकारस्य क्रियापदस्य तत्र प्रयुज्यमाने, लुङ्लकारे क्रियापदे प्रयुज्यमाने तत्र एकवद्भावः भवति इति अस्ति प्रयोजनं सूत्रस्य। अस्तु, पुनः बालमनोरमा व्याख्यामनुसरामः। किं कथयति? अत्र पूर्वं यदुक्तं, पूर्वं किमुक्तं? यदा कठाः कालापाः उदिताः, यदा कठाः कौथुमाश्च प्रतिष्ठिताः, तदा किञ्चिदिदं वक्तव्यमिति कृतसंकेतयोः इदं वाक्यद्वयम्। तर्हि किञ्चिदिदं वक्तव्यम् इति कृतसंकेतयोः इदं वाक्यद्वयम् इत्यस्य अधिका स्पष्टता तत्त्वबोधिन्यां कृतेन विवरणेन ज्ञायते। तच्च अस्माभिः अधुना कृतमेव भवतु। तत्र एव कथयति अग्रे किम्? अत्र उदयप्रतिष्ठयोः, कठकलापस्य उदयः उक्तः केन? उदगात् इति क्रियापदेन। कठकौथुमस्य प्रतिष्ठा उक्ता केन? प्रत्यष्ठात् इति क्रियापदेन। तत्र कथयति अत्र उदयप्रतिष्ठयोः पूर्वसिद्धयोः अनुवादात् एकत्वम्। किं तत्र अनुवादः इत्यस्य अर्थं पश्यन्तु। मूले किमुक्तं? सिद्धस्य उपन्यासः। नाम कठकलापस्य यः उदयः वर्तते, कठकौथुमस्य च या प्रतिष्ठा वर्तते, सा पूर्वमेव सिद्धा वर्तते।
परन्तु पूर्वं सिद्धस्य एव तत्तद् विषयस्य अत्र पुनः उपन्यासः नाम पुनः कथनं द्वयोः केनचित् एकेन विस्मृत्यासीनं प्रति क्रियमाणं वर्तते। अतः सः अनुवादः। अतः तादृश अनुवादे गम्यमाने अत्र एकत्वं भवति। कठकलापं कठकौथुमम् इति कठकलापाः इति बहुत्वं न भवति, कठकौथुमाः इति न भवति। समाहारस्य एकत्वात् प्रकृते एकवद्भावत्वाच्च। अतः कठकलापं कठकौथुमम् इत्येव तत्र व्यवहर्तव्यम् इत्यर्थः। समीचीनम्। तत्र प्रत्युदाहरणानि प्रस्तौति व्याख्याता। किं कथयति? स्थेणोः किम् नाम स्था धातोः अपि च इणगतौ इति धातोः लुङ्लकार क्रियापदे प्रयुज्यमाने सत्येव एषा एकवद्भावव्यवस्था नान्यथा। प्रत्युदाहरति किम्? अभूवन् कठकलापाः इति। अभूवन् इति यः तत्र अभूवन् इति यत् क्रियापदं वर्तते, क्षन्तव्यः, स्थेणोः इति धातोः प्रत्युदाहरणमारब्धं खलु। तर्हि अभूवन् इत्यत्र यः धातुः वर्तते सः धातुः अस्ति भूसत्तायाम् इति। सः धातुः न स्था धातुः वर्तते न च इणगतौ इति धातुः वर्तते। लुङ्लकारः अस्ति तदङ्गीकुर्मः। अभूवन् इत्यत्र लुङ्लकारः एव अस्ति, परन्तु अपेक्षितः धातुः नास्ति। स्था धातुरपि नास्ति, इण धातुरपि नास्ति। अतः कृत्वा कठकलापम् इति एकवद्भावोऽपि न भवति, अपि तु तत्र समाहारोऽपि न भवति। तत्र इतरेतरयोगद्वन्द्वात् कठकलापाः इति बहुवचने एव प्रयुज्यते। अतः कठकलापाः इति प्रयोगः सर्वथा न भवति इति नास्ति, परन्तु तत्र लुङः अप्रयोगे सति भवितुम् अर्हति। लुङः प्रयोगे सति तु तत्र कठकलापमिति एकवद्भाव एव प्रयोक्तव्यः इत्यर्थः। इति प्रथमं प्रत्युदाहरणं प्रस्तुतम्। द्वितीयं प्रत्युदाहरणं वर्तते लुङि किम् नाम लुङि सत्येव इदं भवति। स्था धातुः अस्ति, इण धातुरपि अस्ति, परन्तु लुङ्लकारः नास्ति। तर्हि तत्र एकवद्भावः न भवति। यथा प्रत्युदाहरीत किम्? अतिष्ठन् कठकलापाः, अथवा प्रति उपसर्गः अपि योजयितुम् अत्र शक्यते। प्रत्यतिष्ठन् कठकलापाः इति। तर्हि प्रकृते अस्ति लङ्लकारः। लङ्लकारस्य क्रियापदे प्रयुज्यमाने तु एकवद्भावः नोक्तः। अतः प्रत्यतिष्ठन् कठकालापाः इति वा अथवा अतिष्ठन् कठकालापाः इत्येव प्रयोगः तत्र व्यवहर्तव्यः। अत्र एकवद्भावः भवितुं नार्हति। एवमेव इणधातोः विषये अपि चिन्तयितुं शक्यते। इणधातोः लुङि सत्येव तत्र एकवद्भावः। इणधातोः कदाचित् तत्र लङ्लकारः यदि प्रयुक्तः तदा अयं तत्र प्रयोगः न भविष्यति। अथवा अन्यः कश्चन लकारः प्रयुक्तः तदापि एकवद्भावयुक्तः प्रयोगः न लप्स्यते। समीचीनम्। इति एतावान् विषयः वर्तते अनुवादे चरणानाम् इत्यस्य इति सूत्रान्तर्गतः। इतोपि यदि संशयाः अत्र भवन्ति तर्हि पुनः पुनः पठनीयम्। अन्याः अपि व्याख्याः आश्रयितुं शक्यन्ते, अथवा पुनः पुनः चिन्तनेन सूक्ष्मतया एकैकस्यापि विषयस्य चिन्तनेन सर्वोऽपि विषयः स्पष्टः कर्तुं शक्यते। भवतु इदानीम् अस्माभिः अस्य एकवद्भाव प्रकरणस्य अग्रिमं सूत्रं पठिष्यते। एतावता आहत्य त्रीणि सूत्राणि पठितानि। द्वन्द्वसम्बद्धे तु द्वे एव सूत्रे पठिते एकवद्भाव विधायके। द्वन्द्वश्च प्राणिदूरसेनाङ्गानामिति अनुवादे चरणानाम्।
द्विगुरेकवचनमिति पूर्वं पठितमिति असकृद उक्तमेव। अस्तु, अग्रिमं सूत्रम् इदानीं वयं पठिष्यामः। अग्रिमं सूत्रं वर्तते अध्वर्युक्रतुरनपुंसकम् इति। तत्र पदच्छेदः द्रष्टव्यः आदौ। अध्वर्युः, प्रथमं पदमस्ति अध्वर्युक्रतुः इति। प्रथमा विभक्तेः एकवचनं तत्र भवति। अनपुंसकम् इति इत्यत्रापि प्रथमा विभक्तेः एकवचनं भवति। अध्वर्युक्रतुः इत्यत्र अपि विग्रहः ज्ञातव्यः अस्ति। अनपुंसकम् इत्यत्रापि विग्रहः ज्ञातव्यः अस्ति। किं कथयति चेत्, कथं विग्रहः कर्तव्यः इति चेत् अध्वर्योः क्रतुः, अध्वर्युक्रतुः, अध्वर्युक्रतुः, षष्ठी तत्पुरुषसमासः, सम्बन्धषष्ठी तत्र भवति। न नपुंसकम् अनपुंसकम्, न तत्पुरुषसमासः भवति। न लोपो नयः इत्यनेन नयः लोपः भवति। नपुंसक इत्यत्र तु नयः लोपः न भवति। कुतः? तत्पुरुषप्रकरणे भवन्तः पठितवन्तः सन्ति, स्मारयन्नस्मि। न भ्राण्नपान्न वेदाना इत्यादि सूत्रं पश्यन्तु। तत्र न लोपाभावः निपात्यते। अन्यथा अपुंसकम् इति स्यात्, परन्तु नपुंसकम् इत्येव भवति। न नपुंसकम् अनपुंसकम् इत्येव भवति। अत्र तु नयः लोपः भवितुम् अर्हति। भवतु नाम। प्रकृते अपि तत्र द्वन्द्वश्च प्राणिदूरितेनाङ्गानाम् इत्यतः द्वन्द्वः इति पदमनुवर्तते। द्विगुरेकवचनम् इत्यतः एकवचनम् इत्यनुवर्तते। इदानीं सूत्रार्थं प्रति अस्माभिः गन्तव्यं वर्तते। किं कथयति व्याख्याता तत् पश्यन्तु। अध्वर्युशब्दः अत्र अध्वर्युकर्मविधायक यजुर्वेदपरः। तत्तत् वेदसम्बद्धः यः क्रतुः, क्रतुः नाम यज्ञः, समीचीनम्। यः क्रतुः तत्तत् क्रतुसम्बद्धः, तत्तत् वेदक्रतुसम्बद्धः यज्ञे भवति कश्चन मुख्यः, ब्रह्मा वा अथवा यस्य निर्देशने यज्ञः प्रवर्तते। यथा यजुर्वेदसम्बद्धः यज्ञप्रमुखः भवति अध्वर्युः। क्रमशः यदि गच्छामः, ऋग्वेदसम्बद्धः भवति ऋत्विक्, यजुर्वेदसम्बद्धः भवति अध्वर्युः, सामवेदसम्बद्धः भवति उद्गाता, अथर्ववेदसम्बद्धः भवति होता इति। वैदिकप्रकरणे तत्तत् वेदसम्बद्धाः इमे वेदप्रधान तत्तत् वेदसम्बद्ध क्रतुप्रधानपुरुषाः भवन्ति। अध्वर्युः नाम तस्य सम्बन्धः यजुर्वेदेन सह एव भवति इति। अतः एव कथयति। किं कथयति? अध्वर्युशब्दः अत्र नाम सूत्रे अध्वर्युक्रतुरनपुंसकमिति सूत्रे अध्वर्युशब्दः यः वर्तते सः अध्वर्युकर्मविधायक यजुर्वेदपरः वर्तते। यजुर्वेदेन तस्य सम्बन्धः अतः कृत्वा। समीचीनम्। किमुक्तम्? अध्वर्युकर्म नाम अध्वर्योः यत् कर्म भवति तत्कर्म विधायक यजुर्वेदपरः वर्तते, नाम यजुर्वेदसम्बद्धः अत्र वर्तते। अतः
तदाह किमाह अतः सूत्रार्थमाह कथमाह इति चेत् तत् पश्यन्तु। यजुर्वेद इति मूले पश्यन्तु। यजुर्वेदे विहितः यः क्रतुः, क्रतुः नाम यज्ञः, तद्वाचिनां नाम तत् क्रतुवाचकानाम् इत्यर्थः। नाम तद् यजुर्वेदगतयः यज्ञः, यजुर्वेदगतः यः यज्ञः तद् यज्ञवाचकानाम्, अग्रे कथयति अनपुंसकलिङ्गानां, तद् क्रतुवाचकः शब्दः नपुंसकलिङ्गे न स्यात्, भिन्नलिङ्गे एव स्यात्, पुल्लिङ्गे स्यात् अथवा स्त्रीलिङ्गे स्यात्। अनपुंसकलिङ्गानां द्वन्द्वे एकवत् स्यात्, द्वन्द्वे एकवद् भावः भवति इत्यर्थः इति सूत्रार्थः। इदानीम् उदाहरणं द्रष्टव्यम्। इदानीम् अस्माभिः उदाहरणे तादृशः शब्दः अवलोकयिष्यते यः क्रतुवाचकः वर्तते। क्रतुवाचकः नाम यज्ञवाचकः वर्तते। अपि च सः यज्ञः अध्वर्युसम्बद्धः वर्तते, अर्थात् यजुर्वेदे विहितः यः यज्ञः तत्सम्बद्धः वर्तते। अध्वर्योः सम्बद्धः, अध्वर्यु इति शब्दस्य सम्बन्धः यजुर्वेदेन वर्तते। यजुर्वेदे विहित कर्म विशेषेण वर्तते, अतः अत्र यजुर्वेदे इति अर्थः आयाति। अतः एवं तु न शङ्कनीयं यद् यजुर्वेदार्थः, यजुर्वेद इति शब्दः सूत्रेण पठितः अनुवृत्त्या च न लब्धः, तत्र वैदिकः अयं विषयः भवति इति कृत्वा अध्वर्यु इत्यस्य सम्बन्धः यजुर्वेदेन भवति इति कृत्वा यजुर्वेदे इति तत्र सूत्रार्थकरणसमये लभ्यते। अस्तु, तर्हि यज्ञवाचकः शब्दः अर्थात् क्रतुवाची शब्दः इदानीम् अस्माभिः उदाहरणे दृश्यते, उदाहरणे दृश्यन्ते शब्दाः, द्रक्ष्यन्ते। अपि च तेषां शब्दानां यजुर्वेदेन सह सम्बन्धः भवति। अपि च ते शब्दाः नपुंसकलिङ्गे न भवन्ति, अनुपुंसकलिङ्गाः भवन्ति, तदा एव एकवद्भावः भवति इति स्मर्तव्यम्। भवतु। किम् उदाहरणं कथयति? अर्काश्वमेधम् इति। तत्र कथयति अर्कः महाक्रतुः। यजुर्वेदे कश्चन क्रतुः विधीयते, कश्चन यज्ञः विधीयते, तस्य यज्ञस्य नाम अर्कः इति। स च पुंलिङ्गे भवति, नपुंसकलिङ्गे न भवति इत्यपि स्मरन्तु। ततः कथयति अश्वमेधः नाम प्रसिद्धः। अश्वमेधः यजुर्वेदसम्बन्धः कश्चन क्रतुः प्रसिद्धः विख्यातः वर्तते। कथयति उभौ यजुर्वेदविहितक्रतू इति। नाम द्वौ अपि क्रतू अथवा द्वौ अपि यज्ञौ यजुर्वेदे विहितौ स्तः। अर्कः इति यः यज्ञः इति यः क्रतुः सः अपि यजुर्वेदे विहितः। एवमेव अश्वमेधः इत्यपि यः क्रतुः सः अपि यजुर्वेदे एव विहितः। कथयति अग्रे अर्कस्य च अश्वमेधस्य च, अर्कस्य च अश्वमेधस्य च समाहारः अर्काश्वमेधम् इति भवति। तर्हि अत्र अर्कस्य च अश्वमेधस्य च समाहारः, तत्र वस्तुतः विग्रहः कथं वक्तव्यः? अर्कश्च अश्वमेधश्च तयोः समाहारः। अलौकिक विग्रहः कथम्? अर्कसु अश्वमेधसु। चार्थे द्वन्द्वः इति समासः प्रातिपदिकसंज्ञा सुबुलुक्। अर्काश्वमेध इति आयाति। ततः समाहारे अत्र नपुंसकत्वं भवति, अपि च अध्वर्युक्रतुरनपुंसकम् इत्यनेन एकवद्भावः भवति। अतः अर्काश्वमेधम् इत्येव वयं वदामः। सूत्रस्य सर्वाः अपि अत्र अपेक्षाः वर्तन्ते। यजुर्वेदसम्बद्धः
अयं क्रतुः वर्तते, अपि च शब्दद्वयमपि क्रतुवाचकं वर्तते, अपि च शब्दद्वयमपि अनपुंसकलिङ्गे वर्तते, अर्थात् पुंलिङ्गे वर्तते इत्यर्थः। समीचीनम् इति उदाहरणम्। तत्र वृत्तिकारेण काशिकाकारेण अन्यानि अपि अत्र उदाहरणानि दत्तानि भवन्ति, तानि अपि भवन्तः द्रष्टुं शक्नुवन्ति। यथा सायाह्नश्च अतिरात्रश्च, सायाह्नातिरात्रम्। सायाह्ने क्रियते कश्चन क्रतुविशेषः, सोऽपि यजुर्वेदसम्बद्धः। अतिरात्रे क्रियते कश्चन क्रतुविशेषः, यज्ञविशेषः, सोऽपि यजुर्वेदसम्बद्धः वर्तते। अतः तत्रापि एकपदभावेन सायाह्नातिरात्रम् इति प्रयोगः सिद्ध्यति। तत्र प्रथमावृत्तिकारेण इतोपि उदाहरणं दत्तं। किं? सोमयागराजसूयम्। सोमयागः इति यः क्रतुः सः अपि यजुर्वेदसम्बद्धः एव। राजसूययागः यः वर्तते सोऽपि यजुर्वेदसम्बद्धः एव वर्तते। अपि च पुल्लिङ्गे एव शब्दद्वयमपि भवति। अतः तत्र सोमयागराजसूयम् इति उदाहरणं भवति। एवं खलु? अतः अध्वर्युक्रतुर्नपुंसकम् इत्येतत् सूत्रार्थे उदाहरणे च एतावान् विशेषः वर्तते। अत्र अस्माभिः प्रत्युदाहरणविचारः कर्तव्यः वर्तते। स च प्रत्युदाहरणविचारः अग्रिमपाठे अस्माभिः करिष्यते। अद्य तावत् पाठस्य अत्रैव उपसंहारः भवति। मङ्गलं मुनित्रयं नमस्कृत्य लुप्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः शुभदिनम्।